श्रीगुरुभ्यो नमः। हरिः श्रीयकान्ताय कल्याणनिधये निधयेत्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। अग्निहोत्रं जुहोति अग्निहोत्रमित्यग्निहोत्रं जुहोति यदेव एव किञ्च च यजमानस्य स्वन्तस्य तस्यैव एव तद्रेतः रेतः सिञ्चति प्रजनन इति प्रजननगुंहि प्रजननमिति प्रजननं हि वै वा अग्निः अग्निरथ अथौषधीः ओषधीरन्तगताः अन्तगता दहति अन्तगता इत्यन्तगताः दहरिताः तास्ततः ततो भूयसीः प्रजायन्ते यत् सायं जुहोति रेतः रेत एव तत्सिञ्चति प्रैव एव प्रातस्तनेन जनयति प्रातस्तनेनेति प्रातः स्तनेन जनयति तद्रेतः रेतः सिक्तन्न न त्वष्ट्राविकृतम् अविकृतमित्यविकृतम् प्रजायते यावच्छो वै यावच्छ इति यावत् शः वै रेतसः सिक्तस्य त्वष्टा रूपाणि विकरोति तावच्छः विकरोति तावच्छो वै तावच्छ इति तावत् शः वै तत्र प्रजायते एष वै दैव्यस्त्वष्टायः यो यजते बह्वीभिरुपतिष्ठते रेतस एव सिक्तस्य बहुशो रूपाणि बहुश इति बहुशः रूपाणि विकरोति सः प्रैव एव जायते श्वश्वो भूयान् श्वश्व इति श्वः भूयान् भवति यः य एवं विद्वानग्निमुपतिष्ठते उपतिष्ठत इत्युपतिष्ठते
देवानामासीत् आसीद्रात्रिः रात्रिरसुराणाम् असुराणान्ते ते सुराः असुरायते यद्देवानाम् देवानाम् वित्तम् वित्तम् वेद्यम् वेद्यमासीत् आसीत्तेन तेन सह रात्रिम् रात्रिम् प्राविशन् अविशन्ते ते देवाः देवाहीनाः हीना अमन्यन्त अमन्यन्त ते पश्यन् अपश्यन्नाग्नेयी आग्नेयी रात्रिः रात्रिराग्नेयाः आग्नेयाः पशवः पशव इममेव एवाग्निम् अग्निम् स्तवामसः स नः स्तुतः स्तुतः पशून् पुनः पुनर्दास्यति दास्यतीति इति ते अग्निमस्तुवन् अस्तुवन् सः स येभ्यः स्तुतः स्तुतो रात्रियाः रात्रिया अध्यः पशून्निः निरार्जते आर्जते ते देवाः पशून् भित्वा कामागुम् अकुर्वतयः एवम् अग्निमुपतिष्ठते पशुमान् उपतिष्ठत इत्युपतिष्ठते पशुमान् भवति पशुमानिति पशुमान् भवत्यादित्यः आदित्यो वै वा अस्माल्लोकात् अमुल्लोकम् लोकमैत् ऐत्सः सोमुम् अमुल्लोकम् लोकम् गत्वा पुनरिमम् लोकमभ्यध्यायते अध्यायत्सः स इमम् लोकमागत्य मृत्योः आगत्य मृत्योरबिभेन्मृत्युसंयुतः मृत्युसंयुत इव मृत्युसंयुत इति मृत्युसंयुतः इव हि अयम् लोकः लोकः सः सोमन्यता अमन्यतेवम् इममेव एवाग्निम् अग्निस्तवानि सः समाः स्तुतः सुवर्गम् सुवर्गमिति सुवहागम् लोकम् गमयिष्यतीति इति सः सोऽग्निम् अस्तौत्सः स येन स्तुतः सुवर्गम् सुवर्गमिति सुवहागम् लोकमगमयत् अगमयत्यः य एवम् विद्वानग्निमुपतिष्ठते
उपतिष्ठते सुवर्गम् उपतिष्ठत इत्युपतिष्ठते सुवर्गमेव सुवर्गमिति सुवहागम् एव लोकम् लोकमेति येति सर्वम् सर्वमायुः आयुरेति अभि वै एषः एषोऽग्नि अग्नि अग्नि इत्यग्नि आरोहति रोहति यः येनौ येना उपतिष्ठते उपतिष्ठते यथा उपतिष्ठत इत्युपतिष्ठते यथा खलु खलु वै श्रेयाने श्रेयानभ्यारूढः अभ्यारूढः कामयते अभ्यारूढ इत्यभि आरूढः कामयते तथा तथा करोति करोति नक्तम् उपतिष्ठते तिष्ठते न प्रातः प्रातः सगुंहि नक्तम् नक्तम् व्रतानि व्रतानि सृज्यन्ते सृज्यन्ते सह श्रेयान् श्रेयागिश्च च पापीयान् पापीयागिश्च चासाते आसाते ज्योतिः आसाते इत्यासाते ज्योतिर्वै वा अग्निः अग्निस्तमः तमो रात्रिः रात्रिर्यत् यन्नक्तम् नक्तमुपतिष्ठते उपतिष्ठते ज्योतिषा उपतिष्ठत इत्युपतिष्ठते ज्योतिषैव एव तमः तमस्तरति तरत्युपस्थेयः उपस्थेयोऽग्नि उपस्थेय इत्युपस्थेयः नोपस्थेया उपस्थेया इति उपस्थेया इत्युपस्थेया इत्याहो आहुर्यः यन्नो न्वै वैयः यो हरः अहरहराधृत्य अहरहरित्यहः आहृत्याथ आहृत्येत्याहृत्य अथैनम् एनै याचति याचति सः स इते यन्नो न्वै वैतम् उपाच्छति ऋच्छत्यथ अथ कः को देवानहरः अहरहर्याचिष्यति अहरहरित्यहः याचिष्यतीति इति तस्मान्न नोपस्थेयः उपस्थेयोऽथो उपस्थेय इत्युपस्थेयः अथो खलु अथो इत्यथो खल्वाहुः आहुराशिषे आशिषे वै आशिष इत्याशिषे वैकम् यजमानः यजमानो यजते यजत इति इत्येषा एषा खलु खलु वै आहिताग्नेः आहिताग्नेराशिः
आहिताग्नेरित्याहित अग्नेः आशीर्यते आशीरित्याशीः यदग्निम् अग्निमुपतिष्ठते उपतिष्ठते तस्मात् उपतिष्ठत इत्युपतिष्ठते तस्मादुपस्थेयः उपस्थेयः प्रजापतिः उपस्थेय इत्युपस्थेयः प्रजापतिः पशून् प्रजापतिरिति प्रजापतिः पशून् सृजत असृजत ते सृष्टाः सृष्टा अहोरात्रे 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 इत्यहः रात्रे प्राविशन् अविशन्तान् तान् छन्दोभिः छन्दोभिरनु छन्दोभिरिति छन्दःभिः अन्वविन्दते अविन्दद्यते यच्छन्दोभिः छन्दोभिरुपतिष्ठते छन्दोभिरिति छन्दःभिः उपतिष्ठते स्वम् उपतिष्ठत इत्युपतिष्ठते स्वमेव एव तत् तदनु अन्विच्छति इच्छति न तत्र तत्र जामि जाम्यस्ति अस्तीति इत्याहुः आहुर्यः यो हरः अहरहरुपतिष्ठते अहरहरित्यहः अहः उपतिष्ठत इति उपतिष्ठत इत्युपतिष्ठते इति यः यो वै वा अग्निम् प्रत्यङ्गुपतिष्ठते उपतिष्ठते प्रति उपतिष्ठत इत्युपतिष्ठते प्रत्येनम् येनमोषति ओषति यः परागे विश्वम् प्रजया पशुभिः प्रजयेति प्रजया पशुभिरेति पशुभिरिति पशुभिः एति कवातिर्यङ्गिव कवातिर्यङ्गिति कवातिर्यङ् उपतिष्ठेत तिष्ठेत नैनम् येनम् प्रत्योषति न प्रत्योषतीति प्रति ओषति न विश्वम् प्रजया पशुभिः प्रजयेति प्रजया पशुभिरेति पशुभिरिति पशुभिः एतीत्येति मम नाम प्रथमम् जातवेदः पिता जातवेद इति जातवेदः पिता माता च दधतुर्यत् यदग्रे अग्र इत्यग्रे त्वम् बिभ्रीहि पुनरा आमते मयैतोः ऐतोस्तव ऐतोरित्यायेतोः तवाहम् नाम विभराण्यग्ने अग्न इत्यग्ने मम नाम तव च जातवेदः जातवेदोपाससि जातवेद इति जातवेदः वाससि इव वाससि इति वाससि इव विवसानौ ये विवसानाविति विवसानौ ये चरावः ये इति ये चर
इति चरावः आयुषे त्वम् जीवसे वयम् यथा यथम् यथमिति यथम् परिदधावहै पुनस्ते अग्नये प्रतिविद्धाय अप्रतिविद्धाय नमः अप्रतिविद्धायेत्यप्रतिविद्धाय नमो अनाधृष्टाय नमः अनाधृष्टायेत्यनाधृष्टाय नमः सम्राज इति सम्राजे अषाढो अग्निः बृहद्वया विश्वजिते बृहद्वया इति बृहद्वयाः विश्वजित् सहन्त्यः विश्वजित् सहन्त्यः श्रेष्ठो गन्धर्वः गन्धर्व इति गन्धर्वः त्वत्पितारो अग्ने त्वत्पितार इति त्वत्पितारः अग्ने देवाहुदयस्त्वद्विवाचनाः त्वामाहुदय इति त्वाहुदयः त्वद्विवाचना इति त्वद्विवाचनाः मायुषा गौपत्येन सुहिते मा सुहित इति सुहिते माधाः धाः अयमग्निः अग्निः श्रेष्ठतमोऽयम् श्रेष्ठतम इति श्रेष्ठतमः अयम् भगवत्तमोऽयम् भगवत्तम इति भगवत्तमः अयगुम् सहस्रसातमः सहस्रसातम इति सहस्रसातमः अस्तु सुवीर्यमिति सुवीर्यम् मनोज्योतिः ज्योतिर्दुषतामाज्यम् आज्यम् विच्छिन्नम् यज्ञम् विच्छिन्नमिति विच्छिन्नम् यज्ञगुंसम् इमम् दधात्विति दधातु या इष्टा उषसः उषसो निमृचश्च निमृच इति निमृचः दधामि हविषा घृतेनेति घृतेन पयस्वतीरोषधयः पयस्वद्वीरुधाम् पय इति पयः अपाम् पयसः पयसो यत्पयः पयस्तेन तेन मामिन्द्रसम् सृजेति सृज अग्नेः प्रतपते व्रतम् इति व्रतपतेः व्रतम् चरिष्यामि तच्छकेयम् तत् तन्मे राध्यतामिति राध्यताम् अग्निगुम् होतारमिह तम् तगुम् हुवे देवान् यज्ञियानिह इह यान् हवामहे
हवामह इति हवामहे आयन्तु यन्तु देवाः देवाः सुमनस्यमानाः सुमनस्यमाना वियन्तु सुमनस्यमाना इति सुमनस्यमानाः वियन्तु देवाः देवा हविषः हविषो मे अस्य अस्येत्यस्य कस्त्वाः वायुनक्ति युनक्ति सः सत्वाः वायुनक्तु युनक्तु यानि यानि घर्मे घर्मे कपालानि कपालान्युपचिन्वन्ति उपचिन्वन्ति वेधसः उपचिन्वन्तीत्युपचिन्वन्ति वेधस इति वेधसः ओष्णस्तानि तान्यपि अविव्रते व्रत इन्द्रवायु इन्द्रवायुवि इन्द्रवायु इन्द्रवायु विमुञ्चताम् मुञ्चतामिति मुञ्चताम् अभिन्नो घर्मः घर्मो धीरदानुः धीरदानुर्यतः धीरदानुरिति धीरदानुः यत आत्तः आत्तस्तत् तदगन् अगन् पुनः पुनरिति पुनः यद्ध्वा वेदिः वेदिः परिधयः परिधयश्च परिधय इति परिधयः च सर्वे सर्वे यज्ञस्य यज्ञस्यायुः आयुरनु सञ्चरन्ति चरन्तीति चरन्ति त्रयस्त्रिगुंशत्तन्तवः त्रयस्त्रिगुंशदिति त्रयः त्रिगुंशत् तन्तवो ये ये विदध्निरे विदध्निरे ये विदध्निरैति विदध्निरे य इमम् इमै यज्ञम् यज्ञस्वधया स्वधया ददन्ते स्वधयेति स्वधया ददन्ते तेषाम् छिन्नम् छिन्नम् प्रति प्रत्येतत् एतद्दधामि दधामि स्वाहा स्वाहा घर्मः घर्मो देवान् देवागुम् अपि अप्येतु एत्वित्येतु वैश्वानरो नः न ऊत्या ऊत्या प्रयातु यातु परावतः परावत इति परावतः अग्निरुक्थेन उक्थेन वाहसा वाहसेति वाहसा ऋतावानम् वैश्वानरम् ऋतावानमित्युतावानम् वैश्वानरभृतस्य ऋतस्य ज्योतिषः ज्योतिषस्पतिम् पतिमिति पतिम् अजस्रम् घर्मम् घर्ममीमहे ईमह इतीमहे वैश्वानरस्य दगुंसनाभ्यः दगुंसनाभ्यो बृहत् बृहदरिणात् अरिणादेकः एकस्वपस्यया स्वपस्यया कविः स्वपस्य येतिषु अपस्यया कविरिति कविः उभा पितराः पितरा महयन् महयन्न जायत अजायताग्निः अग्निर्द्यावा पृथिवी द्यावा पृथिवी भूरिरेतसा द्यावा पृथिवी इति द्यावा पृथिवी भूरिरेतसेति भूरि रेतसा पृष्टो दिवि दिवि पृष्टः पृष्टो अग्निः अग्निः पृथिव्याम् पृथिव्याम् पृष्टः पृष्टो विश्वाः विश्वावोषधीः
ओषधीरा आविवेश विवेशेति विवेश वैश्वानरः सहसा पृष्टः पृष्टो अग्निः अग्निः सनः नो दिवासः सरिषः रिषः पातु नक्तमिति नक्तम् जातो यदग्ने भुवना व्यख्यः पशुम् व्यख्य इति अख्यः पशुन्न न गोपार्यः गोपा इति गोपाः तिर्यः परिज्मेति परिज्माः वैश्वानरः ब्रह्मणे विन्द गातुम् यूयम् पात स्वस्तिभिः सदा स्वस्तिभिरिति स्वस्तिभिः सदा नः न इति नः अग्ने शोचिषा शोषुचानः शोषुचान आरोदसी अपृणाः रोदसी इति रोदसी अपृणा जायमान इति जायमानः त्वम् देवागुम् अभिषस्तेरमुञ्चः अभिषस्तेरित्यभिषस्तेः अमुञ्चो वैश्वानर जातवेदो महित्वा जातवेद इति जातवेदः महित्वेति महित्वा अस्माकमग्ने मघवत्सु धारय मघवत्स्विति मघवत्सु धारयानामि अनामि क्षत्रमजरम् सुवीर्यम् सुवीर्यमिति सुवीर्यम् वयम् जयेम शतिनगुम् सहस्रिणम् वैश्वानरवाजम् वाजमग्ने तवोतिभिरित्यूतिभिः वैश्वानरस्य सुमतौ सुमतामिति सुमतौ श्याम राजाहिकम् भुवनानामभिश्रीरित्यभिश्रीः वितो जातो विश्वमिदम् चष्टे वैश्वानरो यतते सूर्येणेति सूर्येण अवते ते हेडो वरुण नमोभिरिति नमःभिः यज्ञेभिरीमहे हविर्भिरिति हविभिः अस्मभ्यमित्यस्माभ्यम् प्रचेतो प्रचेत इति प्राचेतः राजन्नेनागुंसि शिश्रथः कृतानीति कृतानि उत्तमम् वरुण उत्तममित्युत्तमम् वरुणपाशमस्मदव अवाधमम् अधमम् विमध्यमम् श्रथायेति श्रथाय अथा वयमादित्यव्रते तवानागसः अनागसो अदितये
अदितये स्याम स्यामेति स्याम तधिक्रावृण्णो अकारिषम् तधिक्रावृण्ण इति तधिक्रावृण्णः अकारिषम् जिष्णोः जिष्णोरश्वस्य अश्वस्य वाजिनः वाजिन इति वाजिनः सुरभिनः नो मुखाः मुखाकरते करत्र प्रणः न आयोगुंषि आयोगुंषि तारिषते तारिषदिति तारिषते आदधिक्राः दधिक्राः शवसा दधिक्रा इति दधिक्राः शवसा पञ्चकृष्टेः कृष्टेः सूर्यः सूर्य इव ज्योतिषा ज्योतिषापः अपस्ततान ततानेति ततान सहस्रसाः शतसाः सहस्रसा इति सहस्रसाः शतसा वाजी शतसा इति शतसाः वाज्यर्वा अर्वा पृणक्तो पृणक्तो मध्वाः मध्वासम् समिमा इमा वचागुंसि वचागुंसीति वचागुंसि अग्निर्मूर्धा मूर्धा भुवः भुव इति भुवः मरुतो यत् यद्ध हवः वो दिवः दिवः सुम्नायन्तः सुम्नायन्तो हवामहे सुम्नायन्त इति सुम्नायन्तः हवामह इति हवामहे आतु तूणः न उपगन्तन गन्तनेति गन्तन यावः वः शर्म शर्म शशमानाय शशमानाय सन्ति सन्ति त्रिधातूनि त्रिधातूनि दाशुषे त्रिधातूनीति त्रिधातूनि दाशुषे यच्छत यच्छताधि अधीत्यधि अस्मभ्यन्तानि अस्मभ्यमित्यस्माभ्यम् तानि मरुतः मरुतो वियन्त यन्तनयिम् रयिन्नः नो धत्तवृषणः वृषणः सुवीरम् सुवीरमिति सुवीरम् अदितिर्नः न उरुष्यतो उरुष्यत्वदितिः अदितिः शर्म शर्म यच्छतो यच्छत्विति यच्छतो अदितिः पातु पात्वगुंहसः अगुंहस इत्यगुंहसः महीमो ऊषो सुमातरम् मातरगुं सुव्रतानाः सुव्रतानामृतस्य सुव्रतानामिति सुव्रतानाः ऋतस्य पत्नीम् पत्नीमवसे अवसे हुवेम हुवेमेति हुवेम तुविक्षत्रामजरन्ति तुविक्षत्रामिति तुविक्षत्राम् अजरन्तीमुरुचीम् उरुचीगुं सुशर्माणम् सुशर्माणमदितिम् सुशर्माणमिति सुशर्माणम् अदितिगुं सुप्रणीतिम् सुप्रणीतिमिति सुप्रणीतिम् सुत्रामाणम् पृथिवीम् सुत्रामाणमिति सुत्रामाणम् पृथिवीम् व्यामनेहसम् अनेहसगुं सुशर्माणम् सुशर्माणमदितिम् सुशर्माणमिति सुशर्माणम् अदितिगुं सुप्रणीतिम् सुप्रणीतिमिति सुप्रणीतिम् दैवीम् नावम् नावज्ञस्वरित्राम् स्वरित्रामनागसम् स्वरित्रामिति सुहरित्राम् अनागसमस्रवन्तीम् अस्रवन्तीमा आरुहेम रुहेम स्वस्तये स्वस्तय इति स्वस्तये इमागुंसु सुनावम् नावमा
आरुहम् अरुहगुं शतारित्राम् शतारित्रागुं शतस्भ्याम् शतारित्रामिति शतारित्राम् शतस्भ्यामिति शतस्भ्याम् अच्छिद्राम् पारयिष्णुम् पारयिष्णुमिति पारयिष्णुम् श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः ओम्।